सक्षाणि वा अभापायतनम् एवं वेद आयतनवान् भवति चन्द्रमा वा अभापायतनम् यः चन्द्रमस आयतनं वेद आभो वै चन्द्रमस आयतनम् एवं वेद आयतनवान् भवति पर्जन्या वा अभापायतनम् यः पर्जन्यमस आयतनं वेद आवो वै पर्जन्यमस आयतनम् एवं वेद आयतनवान् भवति संवत्सरा वा अभापायतनम् यो संवत्सरा वा अभापायतनम् आवो वै संवत्सरा वा अभापायतनम् एवं वेद योऽर्जुना वा प्रतिष्ठिता वेद प्रत्यवे प्रतिष्ठति यो वेदादौ स्मर प्राक्तो वेदादेव प्रतिष्ठतः तस्य प्रकरति नीलस्य यः परस्य महेश्वरो महेश्वरिः मन्त्रपुष्पाञ्जलिं समर्पयामि। स्वामिन् विशेषदाः ते चतुर्वेदप्रियाः चतुर्वेदम् अवतारयामः हरि ओम वासुदेव सुविनाः सात्पुरुषोत्तमाजकर्मणि हरि ओम अज्ञानादि वेदये ज्ञानोक्षदातये विहोदार्ष्टपुरुषे हरि ओम तन्नो देवीर्विषयामोदविदयेः योर्विश्रवन्दनः हरि ओम हरि ओम हरि ओम। स्वामिन् विशेषदाः शिवागमसूत्रप्रियाः शिवागमसूत्रमवतारयामः। वन्दे सिन्धुमावधिं दुर्गं वन्दे जगत्